गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। व्यक्तमिदं न किञ्चिदभवत् प्राक्कृते प्रश्रये मायायां गुणसाम्यरुत्तविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदा मृदं च समभून् नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमहिष्यता किल भरा नन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनिवः विश्वञ्च कार्यं विभो चिल्लीला हृदिमेयुषी त्वयि ददा निर्लीनता माययुः देशां नैव वदन्त्य सत्त्वमयि भोः सत्यात्मनाधिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च विभार्तकालविगता वीशांसि तृक्षात्मिकां विप्राणे त्वयि सुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततुः तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीधो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽभिनैवापरः कालादि प्रतिबोधितात् भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महाकल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणा सोऽहं च त्रिगुणक्रमा त्रिवितता आसाद्य वैकारिको भूयस्तैजसदामसाविति भवन् नात्येन सर्वात्मना देवानिन्द्रियमाणिनो कृददिशा वादार्कभास्यस्विनो भक्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरका भूमन्मानसबुद्ध्यहङ्कृतिमिलच् सिद्धाख्यवृत्त्यन्वितं तच्चान्दःकरणं विभो तव बलात् सत्त्वां च एवासृजत् जातस्तैजसदो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शप्तो जनी त्वत्फलात् शब्दात् तदस्स सर्जितविभो स्पर्शं तदो मारुतं तस्मात् रूपमतो महोदचरसं दोयं च कन्तं मही एवं माधवपूर्वकलनात् आत्यात्यधर्मान्वितं भूतग्राममिवं त्वमेव भगवन् प्राकाशयस्तामसात् ये ते भूतगणास्तदेन्द्रियगणाः देवाश्च जाताः पृथक् नोषे गुर्भुवनाण्डनिर्मितिविभो विधौ देवैरमीपिस्तथा त्वं नानाविधसुक्तिभिः नुदगुणः तत्त्वान्यमून्या विषं
சேஷ்டாசக்திமுதீர்ய தானி கடயன் हैरण्यमण्डम्बताः अण्डं तक्कलु पूर्वसृष्टसलिले दिष्टत्सहस्रं समाः निर्बिन्दन्न कृधाः चतुर्दश जगत् रूपं विराडाक्वयं साहस्रैः करपातमूतनिवहैर्निःशेषजीवात्मको निर्पातोऽसि मरुत्पुरादिभसमां त्रायस्व सर्वामया। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः।